राधे कृष्ण। ओम श्री गुरुभ्यो नमः। श्रीमन्नारायणीयं दशकं नंबर 23 दक्षचरितं चित्रकेतु उपाख्यानं च। ट्यून् मोक्षार्थ। प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनं व्यतीतसर्गविवृद्धिकामः आविर्बभूवि तततालसतष्टबाहुः तस्मै वरं तदिततां च वधूम् असिग्नीम् तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासं ऋषये स मुमोच शाभम् भक्तोत्तमस्पर्शिरनुग्रहमेव मेने षष्ट्या तदो दुहितृभिसृजतः कुलौकान् दौहित्रसूनुरततस्य स विश्वरूपः त्वत्स्तोत्रवर्णितमजाभय इन्द्रमाझौ देवत्वधीयमहिमा खलु सर्वजैत्रः प्राक्सूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमत तत्र हते सपत्नीः सङ्गैरमुह्य तव शस्तव माययासौ तं नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावतुपदर्श्य सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वतर्चनविधौ नृपतिं ययुङ्क्त स्तोत्रं च मन्त्रमपि नारददोत्तलब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां स हि सब्दरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्नचिरतोऽनुदिभिः प्रसन्नः तत्त्वात्मतत्त्वमनुगृह्य तिरोदधात त्वत्भक्तमौलिरतसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गाभयन् गुणगणं तव सुन्दरीभिः सङ्गादिरेखरहितो ललितं चचार अध्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्गकृतवल्लभमङ्गझारिं तं शङ्करं परिहसन्नुमयाभिषेपे निःसम्भ्रमस्त्वमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वगदनैः समरे विचित्रं शत्रोरपि भ्रममभाष्य गतः पदं ते त्वत्सेवनेन दिदिरिन्द्रवदोत्यतापि तान् प्रत्युतेन्द्रसुकृतो मरुतोऽपि लेभे दुष्टाशयेऽपि सुपदैव भवन्निषेवा तत्तादृशस्त्वमव मां पवनालयेश। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। राधे कृष्ण।